श्रीमान वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निदत्तां सदा हृदि प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकंपया इक्षुसार स्रवन्त्येव यन्मूर्त्या शर्करायितम् प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकंपया इक्षुसार स्रवन्त्येव यन्मूर्त्या शर्करायितम् विगाहे तीर्थबहुलां शीतलां गुरुसंततिं श्रीनिवास दयां बोधी परिवाह परंपरा कृतिन कमलावास कारुण्यै कांतिनो भजे तत्ते यच्छुक्ति रूपेण त्रिवेदी सर्वयोग्यता पराशर मुखान वंदे भगीरथ नये स्थितान कमला कांत कारुण्य गंगा प्लावित मद्विधान अशेष विघ्न शमनम अनिकेश्वरमाश्रये श्रीमद करुणां बोधौ शिक्षा श्रोत इवोत्थितम् समस्त जननीं वंदे चैतन्यस्तन्यदायिनी श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणी वंदे वृषगिरीशस्य महिषीं विश्वधारिणी तत्कृपा प्रतिघातानां क्षमया वारणं यया निशामयतु मां नीला यद्भोगपटलैर्ध्रुवं भावितं श्रीनिवासस्य भक्तदोषेश्वदर्शनम् कमप्यनवधिं वंदे करुणावरुणालयं वृषशैलतटस्थानां स्वयं व्यक्तिमुपागतम् अकिंचन निधिं सूतिं अपवर्ग त्रिवर्गयोः अञ्जनाद्रीश्वर दयां अभिष्टौमि निरञ्जनां अनुचर शक्त्यादि गुणां अग्रेसर बोध विरचिता लोकां स्वाधीन वृषगिरीशां स्वयं प्रभूतां प्रमाणयामि दयां अपि निखिल लोक सुचरित मुष्टिंधय दुरित मूर्चना जुष्टं संजीवयतु दये मां अंजन गिरिनाथ रंजनी भवती भगवती दये भवत्या वृषगिरिनाथे समाप्लुते तुंगे अब्रदिख मज्जनानां हस्तालंबो मदागसामृग्यः कृपणजनकल्पलतिकां कृतापराधस्य निष्क्रियामाध्यां वृषगिरिनाथदये त्वां विदन्ति संसारदारिणीं विभुदाः वृषगिरिगृहमेधिगुणाः बोधबलैश्वर्यवीर्यशक्तिमुकाः तोषा भवेयुरेते यति नाम दये त्वया विना भूताः आसृष्टि संततानां अपराधानां निरोधिनीं जगतः पद्मा सहाय करुणे प्रतिसंचर केलिमाचरसि अचिद विशिष्ठान् प्रलये जन्तूनवलोक्य जात निर्वेदा कर्ण कलेबर योगं वितरसि वृषशैलनाथ करुणे त्वं अनुगुण दशार्पितेन श्रीधर करुणे समाहित स्नेहा शमयसि तम प्रजानां शास्त्रमयेन स्थिर प्रदीपेन रूढा वृषाचलपतेः पादे मुखकांति पत्रलच्छाया करुणे सुखयसि विनतान्
कटाक्ष विटपैः करापचेय फलैः नयने वृषाचलेन्दोः तारा मैत्रीं तथा नया करुणी दृष्टस्त्वयैव जनिमान् अपवर्गमकृष्टपच्यमनुभवति समयोपनथैस्तव प्रवाहैः अनुकम्पे कृतसंप्लवा धरित्री शरणागतसस्य मालिनीयं वृषशैलेश कृषीवलं धिनोति कलशोधति सम्पदो भवत्याः करुणे सन्मति मन्तसंस्कृतायाः अमृतांशमवैमि दिव्यदेहं मृतसञ्जीवनमञ्जनाचलेन्दोः जलधेरिव शीततादये त्वं वृषशैलाधिपते स्वभावभूता प्रलयारपठी नटीं तदीक्षां प्रसभं ग्राहयसि प्रसत्तिलास्यम् प्रणतप्रतिकूलमूलघाति प्रतिगक्कोऽपि वृषाचलेश्वरस्य कलमेयेव सापचाय नीत्या करुणे किङ्करतां तवोपयाति अबहिष्कृतनिग्रहान् विदन्तः कमलाकान्तगुणान् स्वतन्त्रतादीन् अविकल्पमनुग्रहं दुहानां भवतीमेव दये भजन्ति सन्तः कमलानिलयस्त्वया दयाळुः करुणे निष्करुणानिरूपणे त्वम् अत एव हितावकाश्रितानां दुरितानां भवति त्वदेव भीतिः अतिलङ्घितशासनेष्व भीष्णं वृषशैलाधिपतिर्विजृम्भितोष्मा पुनरेव दये क्षमानिदानैः भवती माद्रियते भवत्यधीनैः करुणे दुरितेषु मामकेषु प्रतिकारान्तरदुर्जयेषु खिन्नः कवचायितया त्वयैव शार्ङ्गी विजयस्थानमुपाश्रितो वृषाद्रिम् मयि तिष्ठति दुष्कृतां प्रधानी मितदोषानितरान् विचिन्वति त्वम् अपराधकणैरपूर्णकुक्षिः कमलाकान्तदये कथं भवित्री अहमंस्यपराधचक्रवर्ती करुणे त्वं च गुणेषु सार्वभौमी विदुषी स्थितिं गीधृषीं स्वयं मां वृषशैलेश्वरपादसास्कुरुत्वम् अशिथिलकरणेऽस्मिन् अक्षतस्वासवृत्तौ वपुषि कमनयोग्ये वासमासादयेयम् वृषगिरिकटकेषु व्यञ्जस्तु प्रतीतैः मधुमतनदये त्वां वारिधाराविशेषैः अविदितनिजयोगक्षेममात्मानभिज्ञम् गुणलवरहितं मां गोप्तु कामादये त्वम् पर्वति चतुरैस्ते विभ्रमे श्रीनिवासे बहुमतिमनपायां विन्दसि श्रीधरण्यो फलवितरणदक्षं पक्षपातानभिज्ञं प्रगुणमनुविधेयं प्राप्य पद्मासहायं महति गुणसमाजे मानपूर्वं दये त्वं प्रतिवदसि यथार्हं पाप्मनां मामकानाम् अनुभवितुमघौघं नालमागामि कालः प्रशमयितुमशेषं निष्क्रियाभिर्न शक्यम् स्वयमिति हि दये त्वं स्वीकृतश्रीनिवास शिथिलितभवभीतिश्रेयसे जायसे नः अवतरणविशेषैः आत्मलीलापदेशैः अवमतिमनुकम्पे मन्दचित्तेषु विन्दन् वृषभशिखरिनाथस्त्वन्निदेशेन नूनं भजति शरणभाजां भाविनो जन्मभेदान् परहितमनुकम्पे भावयन्त्यां भवत्यां स्थिरमनुपधिहार्दं श्रीनिवासो तधानः
ललितरुचिषु लक्ष्मी भूमिनीलासु नूनम् प्रतयति बहुमानं त्वत्प्रतिच्छन्दबुद्ध्या वृषगिरिसविधेषु व्याजतो वासभाजां दुरितकलुषितानां दूयमानादये त्वम् करणविलयकाले कान्तिशीकस्मृतीनां स्मरयसि बहुलीलं माधवं सावधानां दिशि दिशि गतिविद्भिर्देशिकैर्नीयमाना स्थिरतरमनुकम्पे स्त्यानलग्नागुणैस्त्वम् परिगतवृषशैलं पारमारोपयन्ती भवजलदिगतानां पोतपात्री भवित्री परिमितफलसङ्कात् प्राणिनः किं पचानाः निगमविपणिमध्ये नित्यमुक्तानुशक्तम् प्रसदनमनुकम्पे प्राप्तवत्या भवत्या वृषगिरिहरिनीलं व्यञ्चितं निर्विशन्ति त्वयि बहुमतिहीनश्रीनिवासानुकम्पे जगति गतिमिहान्यां देवि सम्मन्यते यः सकलु विबुधसिन्धौ सन्निकर्षे वहन्त्यां शमयति मृगतृष्णा वीचिकाभिपिपासाम् आज्ञां ख्यातिं धनमनुचरान् आधिराज्यादिकं वा काले दृष्ट्वा कमलवसतेरप्य किञ्चित्कराणि पद्माकान्तं प्रणिहितवतीं पालनेनन्यसाध्ये सारापि ज्ञा जगति कृतिनः संश्रयन्ते दये त्वां प्राजापत्यप्रभृतिविभवं प्रेक्ष्य पर्याय दुःखं जन्माकाङ्क्षन् वृषगिरिवने जग्मुषां तस्तुषां वा आशासाना कतिचन विभोस्त्वत्परिष्वङ्गदन्यैः अङ्गीकारं क्षणमपि दये हार्दतुङ्गैरपाङ्गैः नाभी पद्मस्फुरणसुभगा नव्यनीलोत्पलाभा क्रीडाशैलं कमपि करुणे वृण्वती वेङ्कटाख्यम् सीता नित्यं प्रसदनवती श्रद्धधानावगाह्या दिव्या काचिज्जयति महती दीर्घिका तावकीना यस्मिन् दृष्टे गतितरसुखैर्गम्यते गोष्पदत्वं सत्यं ज्ञानं त्रिभिरवधिभिर्मुक्तमानन्दसिन्धुं त्वत्स्वीकारात्तमिह कृतिनः सूरिबृन्दानुभाव्यम् नित्या पूर्वं निधिमिव दये निर्विशन्त्यञ्जनाद्रौ सारं लब्ध्वा कमपि महतः श्रीनिवासाम्बुराशेः काले काले घनरसवती कालिकेवानुकम्पे व्यक्तोन्मेषा मृगपतिगिरौ विश्वमाप्याययन्ती लीलोपज्ञं शरति भवती शीतलं सद्गुणौघम् भीमे नित्यं भवजलनिधौ मज्जतां मानवानाम् आलम्भार्थं वृषगिरिपतिस्त्वन्निदेशात् प्रयुङ्क्ते प्रज्ञासारं प्रकृतिमहता मूलभागेन जुष्टम् शाखाभेदैः सुभगमनघं शाश्वतं शास्त्रपाणिम् विद्वत्सेवा कथकनिकषैर्वीतपङ्काशयानाम् पद्माकान्तप्रणयति दये दर्पणं तेष्वशास्त्रम् लीलादक्षां त्वदनवसरे लालयन् विप्रलिप्सां मायाशास्त्राण्यपि दमयितुं त्वत्प्रपन्नप्रदीपान् दैवात् प्राप्ते वृषगिरितटं देहिनि त्वन्निदानात् स्वामिन् पाहीत्यवशवचने विन्दति स्वापमन्त्यम् देव श्रीमान् दिशति करुणे दृष्टिमिच्छं स्वदीयाम् उद्गातेन श्रुतिपरिषदाम् उत्तरेणाभिमुख्यम् श्रेयःसूतिं सकृदपि दये सम्मतां यः सखीं ते शीतोदारां हलभत जनः श्रीनिवासस्य धृष्टिम्
देवादीनाम् अयमरुणताम् देहवत्वेऽपि विन्धन् बन्धान् मुक्तो बलिभिरनघैः पूर्यते तत्प्रयुक्तैः दिव्यापाङ्गम् दिशति करुणेयेषु सद्धेशिकात्मा क्षिप्रम् प्राप्ता वृषगिरिपतिम् क्षत्रबन्ध्वादयस्ते विश्वाचार्या विधिशिवमुखा स्वाधिकारोपरुद्धाः मन्ये माता जडयिव सुते वत्सला माधृशे त्वम् अतिकृपणोऽपि जन्तुरधिगम्य दये भवतीम् अशिथिलधर्मसेतुपदवीम् रुचिरामचिरात् अमितमहोर्मिजालमतिलङ्घ्य भवाम्बुनिधिम् भवति वृषाचलेशपदपत्तननित्यधनी अभिमुखभावसम्पत् अभिसम्भविनाम् भविनाम् क्वचिदुपलक्षिता क्वचिदबङ्घुरगूढगतिः विमलरसा वहा वृषगिरीश दये भवति सपदि सरस्वती वशमयद्यघमप्रतिघम् अपि करुणे जनस्य तरुणेन्दुविभूषणताम् अपि कमलासनत्वमपि धाम वृषाद्रिपतेः तरतमता वशेन तनुतेन नुते विततिः परहितवश्मणा परिपचेलिमकेलिमती धृतभुवना दये त्रिविधगद्यनुकूलतरा वृषगिरिनाथ पादपरिरम्भवती भवति अविदितवैभवापि सुरसिन्धुरिवातनुते सकृदवगाहमानमपतापमपापमपि निगमसमाश्रिता निखिललोकसमृद्धिकरी भजदघकूलमुद्रुजगतिः परितप्तहिता प्रकटितहंसमत्स्यकमटात्यवतारशता विबुधसरिच्रियं वृषगिरीश दये वहसि जगतिमितं पचा त्वदितरा तु दयेतरला फलनियमूजिता भवति सन्तपनाय पुनः त्वमिह निरङ्कुशप्रशकनाधिविभूतिमती वितरसि देहिनां निरवधिं वृषशैलनिधिम् सकरुणलौकिकप्रभुपरिग्रहनिग्रहयोः नियतिमुपाधिचक्रपरिवृत्तिपरम्परया वृषभमहीधरेश करुणे वितरङ्कयताम् श्रुतिमितसम्पदि त्वयि कथम् भविता विषयः वृषगिरिकृष्णमेघजनिताम् जनितापहराम् त्वदभिमतिं सुवृष्टिमुपजीव्य निवृत्तदृशः बहुषु जलाशयेषु बहुमानमपोह्य दये न जहति सत्पथं जगति चातकवत्कृतिनः त्वदुदयतूलिकाभिरमुना वृषशैलजुषा स्थिरचरशिल्पिनैव परिकल्पितचित्रधियः यतिपतियामुनपरभृदयप्रतयन्ति धये जगति हितं ननस्त्वयि भरण्यसनातधिकम् मृदुहृदये दये मृदितकामहिते महिते धृतविबुधे बुधेषु विततात्मधुरे मधुरे वृषगिरिसार्वभौमदयिते महिते महतीम् भवुकनिधे निधेहि भवमूलहरां लहरीम् अकूपारैरेकोदकसमयवैदण्टिखजवैः अनिर्वाप्यां क्षिप्रं क्षपयितुम् अविद्याख्यबडभां कृपे त्वं तत्ताकृत्प्रतिम वृषपृथ्वीधरपतिस्वरूपद्वैकुण्य विगुणनिजबिन्दुप्रभवसि विवित्सा वेताळि विगमपरिशुद्धेऽपि हृदये पडुप्रत्याहारप्रभृतिपुटपाकप्रचकिताः नमन्तस्त्वां नारायणशिखरि कूटस्थकरुणे निरुक्तत्वद्रोहा द्रुपदिसुतनीतिं न जहति
अनन्याधीनः सन् भवति परतन्त्र प्रणमतां कृपे सर्वद्रष्टा गणयति न तेषामपकृतिं पतिस्त्वत्पारार्थ्यं प्रतयति वृषक्षमाधरपतिः व्यवस्थां वैयार्द्याम् इति विघटयन्ती विहरसि अपां पत्युः शत्रून् असहनमुनिर्धर्मनिगळम् कृपे काकस्यैकं हितमिति हीनस्ति स्म नयनम् विलीनस्वातन्त्र्यो वृषगिरिपतिस्त्वद्विहृतिभिः दिशत्येवं देवो जनितसुगतिं दण्डनगतिम् निषादानां नेता कपिकुलपतिः कापि शबरी कुचेलः कुब्जा सा व्रजयुवतयो माल्यकृदिति अमीषां निम्नत्वं वृषगिरिपते रुन्नतिमपि प्रबोधै श्रोतोभिः प्रसभमनुकम्पे समयसि त्वया धृष्टस्तुष्टिं भजति परमेष्टि निजपदे वहन्मूर्तिरष्टौ विहरति मृढानि परिभृडः बिभर्ति स्वाराज्यं वृषशिखरि शृङ्गारि करुणे सुनासुरो देवासुर समरनासुरसुभटः दये दुक्तो तन्वत् व्यतियुत सुधा सिन्धुनयतः त्वदाश्लेषान् नित्यं जनितमृत सञ्जीवनदशाः स्वदन्ते दान्तेभ्यः श्रुतिवदनकर्पूरगुलिकाः विशुन्वन्तश्चित्तं वृषशिखरि विश्वम्भरगुणाः जगज्जन्मस्थेम प्रलयरचना केळिरसिको विमुक्त्येकद्वारं विघटितकवाटं प्रणयिनां इति द्वैयायत्तं द्वितयमुपधीकृत्य करुणे विशुद्धानां वाचां वृषशिखरिनाथस्तुतिपदम् कलिक्षोभोन्मीलक्षितिकलुषकूलङ्कषजवैः अनुच्छेदैरेतैरवटतटवैषम्यरहितैः प्रवाहैस्ते पद्मा सहचरपरिष्कारिणि कृपे विकल्पन्ते नल्पा वृषशिखरिणो निर्जरगुणाः खिलं चेतो वृत्ते किमितमिति विस्मेर भुवनम् कृपे सिंहक्ष्माभृत्कृतमुखचमत्कारकरणम् भरन्यासच्छन्न प्रबलवृजिन प्राभृतभृताम् प्रतिप्रस्थानं ते श्रुतिनगरशृङ्गाडगजुषः त्रिविधचितचित्सत्तास्तेम प्रवृतिनियामिका वृषगिरिविभोरिच्चा सा त्वं परैरपराहता कृपणपरभृत् किं कुर्वाण प्रभूतगुणान्तरा वहसि करुणे वैचक्षण्यं मदीक्षणसाहसे वृषगिरिपतेर्हृत्या विश्वावतारसहायिनी क्षपितनिखिला वध्या देवि क्षमादिनिषेविता भुवनजननी पुंसां भोगापवर्गविधायिनी वितमसि पदे व्यक्तिं नित्यां बिभर्षि दये स्वयं स्वयमुदयिनः सिद्धाद्याविष्कृताश्च शुभालयाः विविधविभवव्यूहावासा परं च पदं विभोः वृषगिरिमुखेष्वेतेष्विच्चावधिप्रतिलब्धये दृढविनिहिता निःश्रेणिस्त्वं दये निजपर्वभिः।
हितमिति जगद्दृष्ट्या क्लुप्तैरक्लुप्तफलान्तरैः अमतिविहितैरन्यैर्धर्मायितैश्च यतृच्छया परिणतबहुच्छद्मा पद्मा सहाय दये स्वयम् प्रतिशशि निजाभिप्रेतं न प्रशाम्यत पत्रपा अतिविधि शिवैः ऐश्वर्यात्मानुभूतिरसैर्जनान् अहृदयमिहोपच्छन्द्यैषाम् असङ्गदशार्थिनी तृषितजनतातीर्थस्नानक्रमक्षपितैन साम् वितरसि दये वीतातङ्गा वृषाद्रिपतेः पदम् वृषगिरिसुधा सिन्धौ जन्तुर्दये निहितस्त्वया भवभयपरीतापच्छित्यै भजन्नघमर्षणम् मुषितकलुषो मुक्तेरग्रेसरैरभिपूर्यते स्वयमुपनतै स्वात्मानन्द प्रभृत्यन्ननुबन्धिभिः अनितरजुषा मन्तर्मूलेऽप्यपाय परिप्लवे कृतविदनघा विच्छिद्यैषां कृपेयमवश्यताम् प्रपदनफलप्रत्यादेशप्रसङ्गविवर्जितम् प्रतिविधिमुपादत्से सार्धं वृषाद्रिहितैक्षिणा क्षणविलयिनां शास्त्रार्थानां फलाय निवेशिते सुरपितृगणे निर्वेशात् प्रागपि प्रलयं गते अधिगतवृषक्ष्मापृत्नाथाम् अकालवशं वदाम् प्रतिभुवमिह व्याचक्युस्त्वां कृपे निरुपप्लवा त्वदुपसदनाधत्यश्वो वा महाप्रलयेऽपि वा वितरति निजं पादाम्भोजं वृषाचलशेखरः ददिह करुणे दत्तत्क्रीडा तरङ्गपरम्परा तरतमतया जुष्टायास्ते दुरत्ययतां विदुः प्रणिहितदियां त्वत्संवृक्ते वृषाद्रिशिखामणौ प्रसृमरसुधा ताराकारा प्रसीदति भावना धृढमिति दये दत्तास्वादं विमुक्तिवलाहकम् निभृतगरुतो नित्यायन्ति स्थिराशयचातकाः कृपे विगतवेलया कृतसमग्रपोषैस्त्वया कलिज्वलनदुर्गते जगति कालमेघायितम् वृषक्षितिधरादिषु स्थितिपदेषु सानुप्लवैः वृषाद्रिपति विग्रहैर्व्यपगताखिलावग्रहैः प्रसूय विविधं जगत् तदभिवृद्धये त्वं दये समीक्षण विचिन्तन प्रभृतिभिः स्वयं दातृशैः विचित्रगुणचित्रितां विविधदोषवैदेशिकीं वृषाचलपतेस्तनुं विशसि मत्स्यकूर्मादिका युगान्तसमयोचितं भजति योगनिद्रारसं वृक्षक्षितिभृतीश्वरे विहरणक्रमाज्जाग्रते उदीर्णचतुरर्नवी कदनवेदिनीं मेदिनीं समुद्रुतवती दये त्वदभिजुष्टया दंश्रया सटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृति परिस्फुरद्भ्रुकुटिकेऽपि वक्त्रे कृते
दये वृषगिरीशितु दनुज डिम्भ सरोज सदृशा दृशा समुदिताकृतिर्दृश्यसे प्रसक्तमधुना विधि प्रणिहितैः सपर्योदकैः समस्तदुरिदच्छिता निगमगन्धिना त्वं दये अशेषमविशेषतस्त्रिजगदञ्जनाद्रीशितुः चराचरमचीकरश्चरणपङ्कजेनाङ्कितम् परश्वत तपोधन प्रतन शत्रतूपाकृत क्षितीश्वर पशु शरत क्षतच कुङ्कुमस्तासकैः वृषाचल दयालुना ननु विहर्तु मालिप्यथाः निधाय हृदये दये निहत रक्षितानां हितम् कृपे कृत जगद्दिते कृपण जन्तु चिन्तामणि रमा सहचरं तदा रघुद्धुरीण यन्त्याद्वया व्यपज्यत सरित्पतिः सकृतवेक्षणात् तत्क्षणात् प्रकृष्ट बहुपातक प्रशम हेतुना सेतुना कृपे पर्वतस्त्वया वृषगिरीशितु क्रीडितम् जगद्दितमशेषतस्तदितमित्थमर्ताप्यथे मदच्चल परिच्युत प्रणत दुष्कृत प्रेक्षितैः हत प्रबलदानवैर्हलदरस्य हेलाशतैः प्रभूत विभुदद्विषद्भरण खिन्न विश्वम्भरा परापनयनच्चलात् त्वमवतार्य लक्ष्मीधरम् निराकृतवती दये निगमसौददीपश्रिया विपश्चिद विगीतया जगति गीतयान्धं तमः वृषाद्रिहयसादिन प्रबलदोर्मरुत्प्रेङ्खितः द्विषास्फुटतटिस्गुणस्त्वतकसेकसंस्कारवान् करिष्यति दये कलिप्रबलघर्मनिर्मूलनः पुनकृतयुगाङ्कुरं भुवि कृपाणधाराधरः विश्वोपकारमिति नाम सदा दुहानाम् अद्यापि देवि भवतीम् अवधीरयन्तम् नाते निवेशय वृषाद्रिपतौ दये त्वं न्यस्तस्वरक्षणभरं त्वयि मां त्वयैव नैसर्गिकेण तरसा करुणे नियुक्ता निम्नेतरेऽपि महिते विततिर्यदि स्यात् विस्मापयेत् वृषगिरीश्वरम् अप्यवार्या वेलातिलङ्घनदशेव महाम्बुराशे विज्ञातशासनगतिर्विपरीतवृत्त्या वृत्रादिभिपरिचितां पदवीं भजामि एवं विधे वृषगिरीशदये महित्वं दीने विभो समयदण्डधरत्वलीलाम् मासाहसोक्तिघनकञ्चुकवञ्चितान्यः पश्यत्सुतेषु विदधाम्यति साहसानि पद्मासहायकरुणे न रुणत्सि किं त्वं घोरं कुलिङ्गशकुनेरिव चेष्टितं मे विक्षेपमर्हसि दये विपलायितेऽपि व्याजं विभाव्य वृषशैलपतेर्विहारम् स्वाधीनसत्त्वशरणि स्वयमत्र जन्तौ द्राकीयसि दृढतरा गुणवागुरात्वम् सन्तन्यमानमपराधगणं विचिन्त्य त्रस्यामि हन्त भवतीं च विभावयामि अह्नाय मे वृषगिरीश दये जहीमाम् आशीविषग्रहणकेलि निभामवस्थाम् औत्सुक्यपूर्वमुपहृत्य महापराधान् मातप्रसादयितुं किच्छति मे मनस्त्वाम्
आलिह्यतान्निरवशेषमलब्धतृप्तिः तां यस्यहो वृषगिरीशधृतादये त्वम् जह्यात् वृषाचलपतिप्रतिघेऽपि न त्वाम् घर्मोपतप्त इव शीतलतामुदन्वान् सा मामरुन्धुतभरण्यसनानुवृद्धिः तद्वीक्षणैः स्पृशदये तव केळिपद्मैः धृष्टेऽपि दुर्बलधियं दमनेऽपि धृप्तं स्नात्वापि धूलिरसिकं भजनेऽपि भीमम् बद्ध्वा गृहाण वृषशैलपते दये मां त्वद्वारणं स्वयमनुग्रह शृङ्खलाभिः नातः परं किमपि मे त्वयि नाथनीयं मातर्दये मयि कुरुष्व तथा प्रसादम् बद्धादरो वृषगिरिप्रणयी यथासौ मुक्तानुभूतिमिह दास्यति मे मुकुन्दः नातः परं किमपि मे त्वयि नाथनीयं मातर्दये मयि कुरुष्व तथा प्रसादम् बद्धादरो वृषगिरिप्रणयी यथासौ मुक्तानुभूतिमिह दास्यति मे मुकुन्दः निःसीमवैभवजुषामिषतां गुणानां स्तोतुर्दये वृषगिरीशगुणेश्वरीं त्वाम् तैरेव नूनम् अवशैरभिनन्दितं मे सत्यापितं तव फलात् अकुतो भयत्वम् अद्यापि तत् वृषगिरीशदये भवत्याम् आरम्भमात्रम् अनिदं प्रथमस्तुतीनां सन्तर्षितस्वपरनिर्वहणासहेताः मन्तस्य साहसमिदं त्वयि वन्दिनो मे प्रायोदये त्वदनुभावमहाम्बुराशौ प्राचेतसप्रभृतयोऽपि परं तटस्थाः तत्रावतेन मतलस्पृशमाप्लुतं मां पद्मापथे प्रहसनोचितं माद्रियेताः वेदान्तदेशिकपदे विनिवेश्य बालम् देवोदयाशतकं येतदवादयन्मां वैहारिकेण विधिना समये गृहीतम् वीणाविशेषमिव वेङ्कटशैलनाथः अनवधिमधिकृत्य श्रीनिवासानुकम्पाम् अवितथ विषयत्वात् विश्वमौव्रीटयन्ती विविधकुशलनीवी वेङ्कटेशप्रसूता स्तुत्रियमनवध्या शोभते सत्त्वभाजा शतकमितमुदारं सम्यक् अभ्यस्यमाना वृषगिरिमधिरुह्य व्यक्तमालोकयन्ती अनितरशरणानाम् आधिराज्येऽभिषिञ्चेत् शमितविमतपक्षा सार्गधन्वानुकम्पा विश्वानुग्रहमातरं व्यतिशजत्स्वर्गा भवर्गां सुधा सद्रीचीमिति वेङ्कटेश्वरकविर्भक्त्या दयामस्तुत पद्यानामिह यद्विधेय भगवत्सङ्कल्पकल्पद्रुमात् जञ्जामारुतधूतचूतनयतः साम्पादिकोऽयं क्रमः कामं सन्तु मितकरं विदगुणावध्यानि पद्यानि नः कस्यास्मिन् शतके सदम्भुकतके दोषश्रुतिं क्षाम्यति निष्पृत्यूह वृषाद्रि निर्जरजरत्कारच्छलेनोच्चलन् दीनालम्बन दिव्यदम्पतिदया कल्लोलकोलाहलः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।